एकदन्तं महाकायं तप्तकाञ्चनसन्निभं लम्बोदरं विशालाक्षं वन्देहं गणनायकम् मौञ्जीकृष्णाजिनधरं नागयज्ञोपभीतिनं बालेन्दुविलसन्मौलिं वन्देहं गणनायकम् अम्बिका मातृभिपरिपालितं भक्तप्रियं मदोन्मत्तं वन्देहं गणनायकम् चित्ररत्नविचित्राङ्गं चित्रबालाविभूषितं चित्ररूपधरं देवं वन्देहं गणनायकम् गजवक्त्रं सुरश्रेष्ठं कर्णचामरभूषितम् पाशाम्बुशधरं देवं वन्देहं गणनायकम् मूषिकोत्तममारुह्य देवासुरमहाहवे योद्धुत्कामं महावीर्यं वन्देहं गणनायकम् यक्षकिन्नरगन्धर्व सिद्धविद्याधरोरगै स्तूयमानं च वरदम् वन्देहम् गणनायकम् सर्वविघ्नहरं देवम् सर्वविघ्नविवर्जितम् सर्वसिद्धिप्रदातारम् वन्देहम् गणनायकम् गणाष्टगमिदं पुण्यम् भक्तियोऽय पढेन्नर विमुक्तसर्वपापेभ्य सर्वाभीष्टम् सर्वा सविन्ददि ॐ श्री महागणपतये नमः